ओडिशाराज्यस्य पुरीनगरे भारतस्य पूर्वसमुद्रतीरे श्रीजगन्नाथमन्दिरः विराजते। मन्दिरोऽयं हिन्दूधर्मे अत्यन्तं पावनः देवालयः अस्ति। अस्मिन् मन्दिरे विष्णोः अवतारस्वरूपस्य श्रीजगन्नाथदेवस्य पूजा भवति। अस्य मुख्यमन्दिरस्य निर्माणम् अवन्तिदेशीयराजा इन्द्रद्युम्नः कारितवान्। एषः मन्दिरः चतुर्धामेषु अन्यतमः। अत्र प्रतिवर्षं समारभ्यमाणः रथयात्रामहोत्सवः अतीव विशिष्टः अस्ति। अस्यां यात्रायां त्रयः मुख्यदेवताः विशालेषु सुसज्जितेषु दारुरथेषु स्थापयन्ते। ते च त्रयः मुख्यदेवताः जगन्नाथः, बलभद्रः, सुभद्रा च। एते देवताः भक्तैः रज्जुभिः आकृष्यन्ते। एते रथाः प्रतिवर्षं नवनिर्मिताः भवन्ति। अयं रथोत्सवः आषाढमासे आचर्यते। यात्रायां देवताः गर्भगृहात् नीत्वा राजमार्गेण गुण्डिचामन्दिरं प्रति किलोमीटर् त्रयं यात्रां कुर्वन्ति। तदा सामान्यजनानां कृते देवदर्शने अवसरः भवति। बहवः महान् पण्डिताः इतः अतीवसम्बन्धं लब्धवन्तः। श्री आदिशङ्कराचार्यः अत्र गोवर्धनपीठं स्थापयामास। एषः पौराणिकः विश्वासः अस्ति यत् भगवतः कृष्णस्य हृदयम् अत्र प्रतिष्ठितम् इति। अस्य देवालयस्य पाकशालायाः महिमा अपारा एव। इयं पाकशाला विश्वस्य द्वितीया बृहत्पाकशाला च वर्तते। अत्रत्यं प्रसादं कदापि व्यर्थं न भवति। तथैव सर्वदा आगतेभ्यः सर्वेभ्यः अपि प्रसादवितरणं भवत्येव। जगन्नाथमन्दिरस्य उपरि यः ध्वजः अस्ति तस्य ध्वजस्य उड्डयनं वायोः विरुद्धदिशि भवति। एवमेव बहवः विशेषाः मन्दिरेऽस्मिन् द्रष्टुं शक्यन्ते। अयं मन्दिरः वैशिष्ट्यानाम् आलयः इव। अस्य महिमा अपारा। सर्वैरपि जीवमाने एकवारं वा अयं पुरीजगन्नाथमन्दिरः द्रष्टव्यः एव। जय जगन्नाथ।